मध्यभूस्तादृशी प्रोक्ता सदनानि च पूर्ववत् मध्यभूस्तादृशी प्रोक्ता सदनानि च पूर्ववत् तन्मध्ये पञ्चभूतानां स्वामिन्यः पञ्च सन्ति च तन्मध्ये पञ्चभूतानां स्वामिन्यः पञ्च सन्ति च हृल्लेखा गगनारक्ता चतुर्थी तु कराळिका हृल्लेखा गगनारक्ता चतुर्थी तु कराळिका महोच्छुष्मा पञ्चमी च पञ्चभूतसमप्रभाः महोच्छुष्मा पञ्चमी च पञ्चभूतसमप्रभाः पाशाङ्कुशवराभीतिधारिण्योमितभूषणाः पाशाङ्कुशवराभीतिधारिण्योमितभूषणाः देवी समानवेषाढ्या नवयौवनगर्विताः देवी समानवेषाढ्या नवयौवनगर्विताः प्रवालसालादग्रे तु नवरत्नविनिर्मितः प्रवालसालादग्रे तु नवरत्नविनिर्मितः बहुयोजनविस्तीर्णो महासालोऽस्ति भूमिप बहुयोजनविस्तीर्णो महासालोऽस्ति भूमिप तत्र चाम्नाय देवीनां सदनानि बहून्यपि तत्र चाम्नाय देवीनां सदनानि बहून्यपि नवरत्नमयान्येव तडागाश्च सरांसि च नवरत्नमयान्येव तडागाश्च सरांसि च